द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति। द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति। द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति। द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति। द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति। द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति। द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति। द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति। द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति। द्वादश ज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति।
द्वादश ज्योतिर्लिङ्गस्तोत्रं सौराष्ट्रे सोमनाथश्च श्रीशैले मल्लिकार्जुनम् उज्जयिना महाकालम् ओङ्कारं ममलेश्वरं परल्या वैद्यनाथश्च डाङ्किन्या भीमशङ्करं सेतुबन्धे तु रामेशं नागेशदारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेश तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेनित्तर सप्तजन्म कृतं पाप स्मरणेन विनश्यति।